श्रीमद्भागवतं पञ्चमस्कन्धः अध चतुर्विंशोऽध्यायः 18 श्लोकः तदोतस्ताद् शुतले उदारस्रवा पुण्यश्लोको विरोचनाद् मजो बलिर्भगवता महेन्द्रस्य प्रियं चिकीर्षमाणे नादेर्लब्धकायो बुद्ध्वा वडुवामनरूपेण पराशिप्तलोकत्रयो भगवत् अनुकम्पयैव पुनः प्रवेशित इन्द्रादिष्व विद्यमानया शुशंवृद्धया श्रियाभिचुष्टः स्वधर्मनि आराधयन् स्वमेव भगवन्तम् आराधनीयमभगत साध्वस आस्तेऽधुनापि नो एवैतत् साक्षात्कारो भूमिदानस्य यत्तत् भगवद्यशेष जीवनीकायानां जीवभूतात्मभूते परमात्मनि वासुदेवेति ततमे पात्र उपवन्ने परया श्रद्धया परमादर समागेतमनसा सम्प्रति पादितस्य साक्षात् अपवर्गद्वारस्य यद्विलनिलयैश्वर्यम् यस्य भावक्षुतपतन प्रस्खलनादिषु विवश सकृन्नामाभिगृह्णन् पुरुष कर्मबन्धन मञ्जसा विधुनोतो यस्य हैव प्रतिपादनम् मुमुक्ष भून्यदैव उपलवन्ते तद्भक्तानामात्मवदां सर्वेषाम् आत्मनि आत्मदयैव न वै भगवान् नूनम् अमुष्यान् जग्राह यदुत पुनरात्मान् स्मृतिमोशनं मायामय भोगैश्वर्यमेवादनुतेति यत्तत् भगवतान् अधिकदार्योपायेन याज्ञाचलेन अपकृतस्व शरीरावशेषितलोकत्रयो वरुणभाषै च सम्प्रति मुक्तो गिरिधर्यां चावविद्ध इति होवाच नूनं पदायं भगवानर्देषु न निष्णातो यो असाविन्द्रो यस्य सचिवो मन्द्राय वृत एकान्ततो बृहस्पतिस्तमधिकाय स्वयम् उपेन्द्रेण आत्मानम् अयाचदात्मनश्चाशिषो नो एव तत्तास्यमदि गम्भीरवयस कालस्य मन्वन्तरपरिवृतं कियल्लोकत्रयमितं यस्यानुदास्यमेवास्मद्पितामह किल वव्रेण तु स्वपितर्यं यदुता कुतो भयं पदं दीयमानं भगवत परमिति भगवतो भरते खलु स्वपितरति तस्य महानुभावस्य अनुपदम् अमृतजितकषाय को वास्मद्विद परिकीन भगवदनुग्रह उपजिगमशतीति तस्यानुचरितम् उपरिष्टात् विस्तरिष्यते यस्य भगवान् स्वयमखिल जगद्गुरुर्नारायणो द्वारि कदा बाणीरवतिष्ठते निजजानान् उपकम्पित कृतयो येन अङ्गुष्ठेन पता दशकन्धरो योजनायुधायुधं दिग्विजय उच्चाटितः।